ओं गं गणपतये नमः। गुं गुरुभ्यो नमः। सं सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। अथ त्रयोदशोऽध्यायः। ऋषिरुवाच एतत्ते कथितं भूपदेवी माहात्म्यमुत्तमम्। एवं प्रभावा सा देवी ययेदं धार्यते जगत् विद्या तयैव क्रियते भगवद्विष्णुमायया। तया त्वमेष वैश्यश्च तयैनान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे। तामुपेहि महाराज शरणं परमेश्वरीम् आराधिता सैव नृणां भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथः सनराधिपः प्रणिपत्य महाभागं तं ऋषिं संशितव्रतं निर्विण्णोतिममत्वेन राज्यापहरणेन च जगाम सद्यस्तपसे स च वैश्यो महामुने सन्दर्शनार्थमम्बाय नदीपुलिनमास्थितः स च वैश्यस्तपस्तेऽपे देवी सूक्तं पठं जपन् तौ तस्मिन् पुलिने देव्याः कृत्वा मूर्तिं महीमयीम् अर्हणां चक्रतुस्तस्याः पुष्पधूपाग्नितर्पणैः निराहारौ यताहारौ तन्मनस्कौ समाहितौ ददतुस्तौ बलिञ्चैव निजगात्रासुरुकुक्षितम् एवं समाराधयतोस्त्रिभिर्वर्षैर्यतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राहचण्डिका। देव्युवाच यत्प्रार्थ्यते त्वया भूप त्वया च कुलनन्दन मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि तत्। मार्कण्डेय उवाच ततो वव्रे नृपो राज्यामविभ्रंशस्य जन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात्। सोऽपि वैश्यस्ततो ज्ञानं वव्रे निर्विन्नमानसः ममेत्यहमिति प्राज्ञसङ्गविच्युतिकारकं। देव्युवाच स्वल्पैरहोभिनृपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपूर्णस्खलितं तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्मदेवाद्विवस्वतः सावर्णिको मनुर्नाम भवान् भुवि भविष्यति वैश्यवर्यत्वया यश्च वरोऽस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिद्धै तव ज्ञानं भविष्यति। मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलिषितं वरं बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता। एवं देव्या वरं लब्ध्वा सुरथक्षत्रियर्षभः सूर्याज्जन्मसमासाद्या सावर्णिर्भविता मनुः क्लीं ॐ। इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये त्रयोदशः। जगदम्बार्पणमस्तु।